नमस्कारः। छात्रा संस्कृतभाषाया आङ्ग्लभाषायाम् अनुवादविधि इति विषयस्य अन्तर्गते अद्य वयं तिङन्तपदानां विषये चर्चां करिष्यामः। अद्य अस्माकं पठनीया विषयाः सन्ति। वाक्ये क्रियाघटनस्य क कालः इति निश्चित्य एव आङ्ग्लभाषायां टेन्स्, संस्कृतभाषायां च लकारः प्रयुज्यन्ते। सामान्यतः त्रयः काला वर्तमान, भूत, भविष्य चेति। परम् एतेषां भेदाः अपि विद्यन्ते। क्रियापदानां कालः अर्थः च ज्ञानं कथं विवेचितं भवतीति अत्र ज्ञास्यामः। सर्वप्रथमं धातूनां गणविभागः कीदृशः इति अधिगमिष्यामः। तदनन्तरं कालानाम् अर्थानां च विवेचनं करिष्यामः। अन्ते लकाराणाम् आङ्ग्लभाषाया च कालनिरूपणम् अधिगमिष्यामः। क्रियावाचिनो भवाद्योः धातुसंज्ञाः स्युः। धातवो 10 गणतया विभिज्यन्ते। ते च भवादि, अदादि, जुहोत्यादि, दिवादि, स्वादि, तुदादि, रुधादि, तनादि, क्रयादि, चुरादि इति। संस्कृतभाषायां 6 कालाः, 4 अर्थाः च सन्ति। अतः प्रायः सर्वेभ्यो धातुभ्यो 10 लकाराः भवन्ति। संस्कृतभाषायां विभिन्नक्रिया अभिव्यक्तुम् अनेके धातवः विद्यन्ते। येषु तिङ् प्रत्ययान् योजयित्वा क्रियापदानि भवन्ति। तिङ् उभयोपदयोः त्रयस्त्रिकाक्रमात् प्रथमपुरुष, मध्यमपुरुष, उत्तमपुरुष संज्ञाः स्युः। अत्र तिङन्त अन्तर्गते लट् लकारस्य प्रारूपः वर्तते। 3 पुरुषाः सन्ति: प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः। ते 3 वचनानि सन्ति: एकवचनं, द्विवचनं, बहुवचनं। प्रथमपुरुषस्य एकवचने पठति, द्विवचने पठत, बहुवचने पठन्ति रूपं भवन्ति। मध्यमपुरुषस्य एकवचने पठसि, द्विवचने पठथ, बहुवचने पठथ। उत्तमपुरुषस्य एकवचने पठामि, द्विवचने पठावः, बहुवचने पठामः इति रूपः भवन्ति। अधुना संस्कृतभाषाया धातवः द्विधा: परस्मैपदी। अत्र क्रियाफले अन्यगामिनी सति परस्मैपद प्रत्यययुक्ता वर्तते। आत्मनेपदी। क्रियाफले कर्तृगामिनी सति आत्मनेपद प्रत्यययुक्ता भवति। उभयपदी। केचन धातवः उभयपदिनः सन्ति। ते उभयपदे कथ्यन्ते। यदा क्रिया स्वार्थे तदा आत्मनेपदस्य प्रत्ययः प्रयुक्ता भवन्ति। यदा परार्थे तदा परस्मैपदाय। यथा स यज्ञं यजते। यजते आत्मनेपदी रूपं वर्तते। अत्र स्वार्थे ही सैक्रिफाइसेस फॉर हिमसेल्फ। स यज्ञं यजति, परार्थे यज्ञं करोति, अतः परस्मैपदी यजति रूपं प्रयुक्तं भवति। अधुना वयं काला अर्थः च व्याख्यास्यामः। वर्तमान क्रियावृत्ते धातो लट् स्यात्। भूत अनदन परोक्षार्थं वृत्तेः धातो लिट् स्यात् परोक्षत्वं। प्रयोक्तु इन्द्रियगोचरत्वं परोक्षत्वं। भविष्यत् अनद्यतने अर्थे धातो लुट् स्यात् सुदूर भविष्यत् अर्थे। भविष्याद् अर्थाद् धातो लृट् स्यात्। विधि धृत्यादे कार्येषु प्रवर्तनं, निमन्त्रणम्, आमन्त्रणम्, अधीष्ठ सत्कारपूर्वको व्यापार अधीष्ठ इति। प्रार्थना याच्या रूपेषु अर्थेषु वाच्येषु लोटः लोट् लकार स्यात्। अनतन भूतार्थवृत्ते धातोर् लङ् स्यात्। अतीतरात्रेर् अन्त्ययामेन आगामी रात्रेः अद्ययामेन च सहितो
दिवसः अद्यतन, तद्भिन्नो अनद्यतन। विद्यादिषु अर्थेषु लिङ् स्यात्। भूतार्थवृत्ते धातुर्लुङ् स्यात्। आङ्ग्लभाषायां पास्ट परफेक्ट, संस्कृते भावे सप्तमी कृत्वा प्रत्ययन्तेन वा अनुद्यते। अस्तङ्गते सूर्ये स आगच्छत् इति। आशीषि लिङ् लोटौ। हेतु हेतुमत् भावादि भविष्यत् अर्थे लिङ् स्यात्। संस्कृत साहित्ये काला अर्था च अस्मिन् चार्टे प्रदर्शितानि। वर्तमान काल आङ्ग्लभाषायां प्रेजेंट टेंस, संस्कृत भाषायां लट् लकार प्रयुज्यते। अनद्यतन भूताय लङ् लकार इम्परफेक्ट टेंस। परोक्ष भूताय लिट् लकार परफेक्ट टेंस। सामान्य भूत कालाय लुङ् लकार ओस्ट्रिक टेंस। अनद्यतन भविष्यत् कालाय लुट् लकार फर्स्ट फ्यूचर टेंस। सामान्य भविष्यत् कालाय लिट् लकार सिंपल फ्यूचर। आज्ञा अर्थे लोट् लकार इम्परेटिव मूड। विधि अर्थे विधि लिङ् स्यात् पोटेंशियल मूड। क्रियातिपत्ति अर्थे रिङ् स्यात् कंडीशनल मूड। आशि अर्थे आशि लिङ् भवति बेनिडिक्टिव मूड। संस्कृत भाषायाम् अपूर्ण वर्तमान कालबोधनाय प्रेजेंट प्रोग्रेसिव इम्परफेक्ट लट् लकार प्रयुज्यते। यथा शी इज टेकिंग वाटर। शी इज टेकिंग वाटर कंटिन्यूस टेंस। इयं जलं वहति। अत्र सिंपल लट् लकारस्य प्रयोगः। परं लट् लकारः अन्यत्रापि प्रयुज्यते। यथा लट् लकारस्य प्रयोगं तात्कालिक भविष्यत् अर्थे अपि वर्तते। लट् लकारः केवलं वर्तमानकाले एव न प्रयुक्तं वर्तते, अपि तु तात्कालिक भविष्यत् अर्थे अपि वर्तते। यथा एष गच्छामि, हेयर आई गो, दैट इज आई शेल गो। परं क्रिया अत्र लट् लकारस्य प्रयुक्ता भवति। तात्कालिक अतीतार्थे अपि लट् लकारस्य प्रयोगं भवति। यथा कदा त्वं नगराद् आगतोसि, अद्य आगच्छामि। कथाप्रसंगे प्रयुक्ता लट् लकार भूतकालं प्रतिपादयति। यथा हस्ति ब्रूते कस्त्वं। यदा प्रश्नवाचक अव्ययपदेन सह लट् लकारः प्रयुज्यते तदा तेन पदेन इच्छार्थे भविष्यत्कालः प्रयुज्यते। यथा किं करोमि, व्हाट शैल आई डू। क्व गच्छामि, वेयर शैल आई गो। यत्र आङ्ग्लभाषायां प्रतिदिनं करणीयकार्यस्य अर्थज्ञापनार्थं यूज् टू इति शब्द प्रयुज्यते, तत्र संस्कृतभाषायां लट् लकारस्य प्रयोगं विहितम् अस्ति। यथा राम यूज् टू स्लीप आफ्टर हैविंग फूड। राम भोजनं कृत्वा स्वपिति। यावत्, पुरा, यदा इत्यादि अर्थकै अव्ययी योगे वर्तमानकालः भविष्यत्कालं प्रतिपादयति। यथा यावत् परा पतति तावद् अप्सर्पतः। यदा कदा हेतु हेतुमद्भाव युक्त वाक्ये भविष्यत् अर्थे लट् लकारः प्रयुज्यते। यो ददाति स स्वर्गं याति। ही हू ऑफर्स फूड गोes टू हेवन। लट् लकारे स्म इति अव्यय योजनेन भूतकालः प्रतिपाद्यते। यथा कस्मिंश्चित् वने भास्कुरको नाम सिंहः प्रतिवसति स्म। द लायन नेम्ड भास्कुरः लिव्ड इन अ फॉरेस्ट। भूतकालाय त्रय लकारा लङ् लिट् लुङ्। भविष्यत्कालाय द्वौ लकारौ लुट् लिट् स्यात्। भूतकालः संस्कृत भाषायां भूतकालः त्रिविधः, अतएव त्रयः लकारा भूतकालाय। अनद्यतन भूत इम्परफेक्ट पास्ट, यत्र क्रिया अद्य न कृता अस्ति तत्र लङ् लकारः प्रयुज्यते। परोक्ष भूत परफेक्ट पास्ट, क्रिया यदा सुदूर भूतकाले घटिता अस्ति तदा लिट् लकारः प्रयुज्यते। सामान्य भूत, यत्र लुङ् लकारः प्रयुज्यते। भविष्यत्कालः संस्कृत भाषायां भविष्यत्कालः
द्विविध। अनद्यतन भविष्यत् सुदूर भविष्य कथने लुट् लकारः प्रयुज्यते, अस्य अत्यल्प प्रयोगः लभ्यते। सामान्य भविष्यत् काले लिट् लकारः प्रयुज्यते। आङ्ग्लभाषायां भविष्यत् कालबोधनाय विल् शेल् व प्रयुज्यते। यदा भविष्यकालीन क्रियायाः सन्निकटता प्रदर्शितव्या भवति तदा लट् लिट् लकारः व प्रयुज्यते। यथा कदा गमिष्यसि, एष गच्छामि, गमिष्यामि वा। यदा कदा आज्ञार्थे सम्मानपूर्वकं कथने च लिट् लकारः भवति, यथा तदा मम पाशान् छेत्स्यति। आङ्ग्लभाषाया समं संस्कृतभाषायाम् अपि लोट् लकारः मध्यमपुरुषे आज्ञा, प्रार्थना, निमन्त्रण, उपदेश अर्थे प्रयुज्यते। यथा आज्ञार्थे शृणुत रे पौरः, लिसन् ओ सिटिजन्स्। याच्यार्थे परित्रायध्वं परित्रायध्वं, हेल्प् हेल्प्। उपदेशार्थे भज क्षमां, फॉरगिव। स्म इति शब्देन सह लोट् लकारः प्रार्थना सूचनार्थं प्रयुज्यते। यथा कर्मवाच्ये लोट् लकारस्य प्रयोगः प्रायः नम्रता सूचनार्थं प्रयुज्यते। यथा आस्यतां, प्लीज सिट डाउन। लोट् लकार मध्यम पुरुषे प्रथम पुरुषे च आशी अर्थे स्यात्। पर्जन्य काल वर्षी भवतु, मे इट रेन टाइमली। मध्यम पुरुषे लोट् लकारः आदेशं प्रतिपादयति। यथा ग्रामं गच्छ, गो टू विलेज। यदा कस्यचित् कार्यस्य आवृत्ति स्यात् तदा लोट् लकारः मध्यम पुरुषे प्रयुज्यते, यद्यपि क्रिया कस्यचित् अपि कालस्य भवेत्। यथा याहि इति याति, ही गोज़ रिपीटेडली। आज्ञा, इच्छा, प्रार्थना, उपदेश आदय इति अर्थे विधिलिंग प्रयुज्यते। यथा ग्रामं गच्छे, गो टू विलेज। उपदेशार्थे आपदर्थं धनं रक्षेत्, सेव फॉर द रेनी डेज। इच्छार्थक धातुभिः विधिलिंग लोट् वा स्यात्। यथा इच्छामि भोजनं भक्षेत्, भक्षतु वा भवान्। आई वॉन्ट दैट यू शुड ईट फूड। हेतु हेतुमद्भावे यत्र एकं कथनम् अपरे कथने तस्य हेतुरूपे आश्रितं भवेत् तत्र विधिलिंग स्यात्। यथा यदत्र तात् सन्निहितो भवेत् ततः किं भवेत्। आङ्ग्लभाषायां मे, शेल, शुड, विल, वुड, कुड, माइट इत्यादयः एतेषां प्रयोगे विधिलिंग प्रयुज्यते। लिंग लकार हेतु हेतुमद् भावादि भविष्यतर्थे लिंग लकारः प्रयुज्यते। आशीर्लिंग आशीर्वाद इत्यादयः अर्थे आशीर्लिंग प्रयुज्यते। उत्तम पुरुषे प्रयुक्तं पदं वक्तायाः इच्छां प्रकटयति। यथा कृतार्थं भूयांसं, मे आई सक्सीड। आङ्ग्लभाषायाम् अपूर्ण वर्तमान प्रेजेंट कंटिन्यूअस, अपूर्ण भूत पास्ट कंटिन्यूअस, अपूर्ण भविष्यत् फ्यूचर कंटिन्यूअस। संस्कृत भाषायां कालानां सामान्य रूपेण प्रयुज्यते। अपूर्ण वर्तमान लट् लकार रूपेण, अपूर्ण पास्ट लंग रूपे, अपूर्ण भविष्यत् सामान्य लिट् रूपेण प्रयुज्यते। यथा ही इज प्लेइंग, स क्रीडति, ही इज प्लेइंग आङ्ग्लभाषायां प्रेजेंट कंटिन्यूअस अपूर्ण वर्तमान, परं संस्कृत भाषायाम् एतत् सामान्य लट् लकारे एव प्रयुज्यते, क्रीडति। दे वर स्टडिंग, ते अपठत्, ही विल बी लर्निंग लेसन, स पाठम् अध्येष्यते। यत्र क्रिया निश्चित रूपेण अनुष्ठिता वर्तते तत्र संस्कृत भाषायाम् एव, नूनं, खलु इत्यादयः अव्ययानां सामान्य लट् लङ् वा लकारस्य प्रयोगं भवति। यथा आई डू कंसिडर यू गिल्टी, अत्र निश्चित रूपेण डू कंसिडर,
अहं त्वाम् अपराधिनं मन्ये खलु, अन्ते खलु इति प्रयुक्तम्। ही डिड टेल अ लाई, स अनृतम् अवदत् एव, अत्र एव अन्ते प्रयुक्तः। आङ्ग्लभाषायां पूर्णवर्तमानः प्रेजेंट परफेक्ट संस्कृतभाषायां लुङ् लकारेण अथवा कत्वतु कृदन्तेन व्यक्तः क्रियते। यथा आई हैव डन माय वर्क, अहं मम कार्यं सम्पादितवान्, अत्र कत्वतु प्रयोगं विद्यते। आङ्ग्लभाषायां भविष्यत्कालं प्रतिपादनार्थं प्रथमपुरुषे विल, उत्तमपुरुषे शैल शब्दः विहितः। संस्कृतभाषायाम् एषाम् अनुवादः रिट् लकारेण विधिलिङ्ग् लकारेण वा भवति। यथा आई शैल डू इट, अहं तत् कुर्यां करिष्यामि वा। तो अत्र शैल विल प्रयोगे रिट् लकार संस्कृतभाषायाम् अथवा विधिलिङ्ग् लकार लकारस्य प्रयोगं भवति। ही विल गो देयर, स तत्र गच्छेत् गमिष्यति वा। परं दृढनिश्चयं प्रकटयितुम् आङ्ग्लभाषायां प्रथमपुरुषे शैल, उत्तमपुरुषे विल शब्दस्य प्रयोगं भवति। संस्कृतभाषायां तु एव, खलु, ननु इत्यादिभिः शब्दैः सह लिट् लकारस्य प्रयोगः भवति, अथवा ईप्सितार्थक धातो वर्तमानकालः प्रयुज्यते। यथा आई विल डू इट, अहं तत् करिष्यामि एव। आई उत्तमपुरुषस्य कर्ता भवति। अत्र आङ्ग्लभाषायाः सामान्यनियमेन अनुसारेण शैल प्रोक्तव्यः, परम् अत्र विल दृढसङ्कल्पं प्रकटयति, अतः आई सह विल इति शब्दस्य प्रयोगः भवति। एतादृशं वाक्ये संस्कृतभाषायाम् अहं तत् करिष्यामि एव, अन्ते एव इति अव्ययः प्रयुक्तः भवति। अहं तत् कर्तुम् इच्छामि। आङ्ग्लभाषायां शैल शब्दस्य मध्यमपुरुषेण सह प्रयोगः आदेशार्थं प्रकटयति। संस्कृतभाषायाम् अस्यानुवादे विधिलिङ्ग् लकारः अथवा तव्यत्, अनियर्, यत्, ण्यत् वा प्रत्ययानां प्रयोगः भवति। यथा यू शैल नॉट किल हिम, त्वया स नैव हन्तव्यः, तव्य प्रत्यय प्रयुक्तव्यः। यदा विल शैल प्रश्नवाचक वाक्ये मध्यमपुरुषेण तथा च प्रथमपुरुषेण सह प्रयुक्तं भवति, तदा संस्कृतभाषायां विधिलिङ्ग् लोट् लकार वा प्रयुज्यते। यथा शैल आई और ही गो, गच्छतु किं वा। परं यदि भविष्यत्कालस्य एव निर्देशं वर्तते, तदा लिट् लकारस्य प्रयोगम् एव भवति। यथा विल ही गो देयर, तत्र गमिष्यति किं, तो अत्र लिट् लकारस्य एव प्रयोगः विहितमस्ति। धातुना सह प्रत्ययोगेन भिन्नार्था प्राप्यन्ते। ते सन्ति चतुर्विधः। ऋजन्त कॉजल फॉर्म, प्रेरक व्यापारे प्रेरणार्थे वाच्ये धातोर् णिच् स्यात्। ऋजन्तात् धातो आत्मनेपदं स्यात् कर्तृगामिनी क्रियाफले। यथा स तं हासयति, हसति, हासयति। हासयति ऋजन्त रूपेण हासयति। ही मेक्स हिम लाफ, ही लाफ्स, स हसति। परम ही मेक्स हिम लाफ, स तं हासयति। सनन्त यदा धातो इच्छायाम् अर्थे भवति, तदा सन प्रत्यान्तरूपं भवति। यथा स पिपठिष्यति, ही डिज़ायर्स टू स्टडी। स पठितुम् इच्छति, अस्मिन् अर्थे एव सन प्रत्यय अपि प्रयुज्यते। स पिपठिष्यति। यङन्त फ्रीक्वेंटेटिव फॉर्म, पुनः पुनः भवति इत्यर्थे धातो यङ् स्यात्। यथा स जगम्यते, ही गोज़ रिपीटेडली। पुनः पुनः भवति, पुनः पुनः ज्ञाति, अत्र स जगम्यते यङ् प्रत्ययस्य प्रयोगः विहितः। नाम धातु नॉमिनल वर्ब, यदा संज्ञाक्रियापदं भवति, यथा स कालिदासायते, ही एक्ट्स लाइक कालिदास। कालिदास इज सुबंत,
संज्ञापदं he acts like Kalidas. एतदर्थं संस्कृतभाषायां नाम धातु प्रयोगं भवति स कालिदासायते। छात्रा, अधुना अस्य पाठस्य उपसंहारः करिष्यामः। वाक्ये क्रियाघटनस्य क कालः इति निश्चित्य एव आङ्ग्लभाषायां टेन्स्, संस्कृतभाषायां च लकारः प्रयुज्यते। सामान्यतः त्रयकाला वर्तमान भूत भविष्यत् चेति, परम् एतेषां भेदाः अपि विद्यन्ते इति सारूपेण ज्ञातमत्र। क्रियापदानां कालाः अर्थानां च ज्ञानम् अपि विवेचितं भवति अत्र। अग्रिमपाठे अनुवादस्य अपेक्षया कारकविभक्तीनाम् उपपदविभक्तीनां च ज्ञानम् अधिगमिष्यामः। धन्यवादः।